श्रीहनुमान द्वादशनाम स्तोत्रम्। हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः, रामेष्टः फाल्गुनसखः, पिङ्गाक्षो मितविक्रमः, उदधिक्रमणश्चैव सीताशोकविनाशनः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं 12 नामानि कपीन्द्रस्य महात्मनः, स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति, रणे च विजयी भवेत्। राजद्वारे गह्वरे च भयं नास्ति कदाचन। हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः, रामेष्टः फाल्गुनसखः, पिङ्गाक्षो मितविक्रमः, उदधिक्रमणश्चैव सीताशोकविनाशनः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं 12 नामानि कपीन्द्रस्य महात्मनः, स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति, रणे च विजयी भवेत्। राजद्वारे गह्वरे च भयं नास्ति कदाचन। हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः, रामेष्टः फाल्गुनसखः, पिङ्गाक्षो मितविक्रमः, उदधिक्रमणश्चैव सीताशोकविनाशनः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं 12 नामानि कपीन्द्रस्य महात्मनः, स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति, रणे च विजयी भवेत्। राजद्वारे गह्वरे च भयं नास्ति कदाचन। हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः, रामेष्टः फाल्गुनसखः, पिङ्गाक्षो मितविक्रमः, उदधिक्रमणश्चैव सीताशोकविनाशनः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं 12 नामानि कपीन्द्रस्य महात्मनः, स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति, रणे च विजयी भवेत्। राजद्वारे गह्वरे च भयं नास्ति कदाचन। हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः, रामेष्टः फाल्गुनसखः, पिङ्गाक्षो मितविक्रमः, उदधिक्रमणश्चैव सीताशोकविनाशनः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं 12 नामानि कपीन्द्रस्य महात्मनः, स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति, रणे च विजयी भवेत्। राजद्वारे गह्वरे च भयं नास्ति कदाचन। हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः, रामेष्टः फाल्गुनसखः, पिङ्गाक्षो मितविक्रमः, उदधिक्रमणश्चैव सीताशोकविनाशनः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं 12 नामानि कपीन्द्रस्य महात्मनः, स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति, रणे च विजयी भवेत्। राजद्वारे गह्वरे च भयं नास्ति कदाचन। हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः, रामेष्टः फाल्गुनसखः, पिङ्गाक्षो मितविक्रमः, उदधिक्रमणश्चैव सीताशोकविनाशनः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं 12 नामानि कपीन्द्रस्य महात्मनः, स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति, रणे च विजयी भवेत्। राजद्वारे गह्वरे च भयं नास्ति कदाचन। हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः,
रामेष्टः फाल्गुनसखः पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गह्वरे च भयं नास्ति कदाचन हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गह्वरे च भयं नास्ति कदाचन हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गह्वरे च भयं नास्ति कदाचन हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गह्वरे च भयं नास्ति कदाचन हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गह्वरे च भयं नास्ति कदाचन हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गह्वरे च भयं नास्ति कदाचन हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गह्वरे च भयं नास्ति कदाचन हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः
पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव शीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गह्वरे च भयं नास्ति कदाचन हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव शीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गह्वरे च भयं नास्ति कदाचन हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव शीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गह्वरे च भयं नास्ति कदाचन हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव शीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गह्वरे च भयं नास्ति कदाचन हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव शीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गह्वरे च भयं नास्ति कदाचन हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव शीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गह्वरे च भयं नास्ति कदाचन हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव शीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गह्वरे च भयं नास्ति कदाचन।